ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಶ್ರೀ ದಂಡಪಾಣಿ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ದಂಡಪಾಣಿ ಅನ್ನುವುದು ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ಹೆಸರು. ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪ್ರತಿ ಮಂಗಳವಾರ ಪೂರ್ತಿ 108 ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ನಾಗದೋಷ ಮತ್ತು ರಾಹುಕೇತು ದೋಷದಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ. ಸಕಲ ಸಾಂಸಾರಿಕ ಸುಖ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ದುಃಖಗಳು ನಾಶವಾಗುತ್ತವೆ, ಆನಂದ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಮಕ್ಕಳು ಓದಿನಲ್ಲಿ ಆಸಕ್ತಿಯನ್ನು ತೋರಿಸುತ್ತಾರೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ನಿಮಗೆ ಪಿತ್ತದೋಷದಿಂದ ಅಜೀರ್ಣ, ಗ್ಯಾಸ್ಟ್ರಿಕ್ ಮುಂತಾದ ಸಮಸ್ಯೆಯಾಗುತ್ತಿದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಒಂದು ಲೋಟ ನೀರಿಗೆ 1 ಚಮಚ ಜೀರಿಗೆಯನ್ನು ಹಾಕಿ ಚೆನ್ನಾಗಿ ಬಿಸಿ ಮಾಡಿ ಕಷಾಯವನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ. ಈ ಕಷಾಯಕ್ಕೆ 1 ಏಲಕ್ಕಿಯ ಬೀಜಗಳನ್ನು ಪುಡಿ ಮಾಡಿ ಹಾಕಿ ಚೆನ್ನಾಗಿ ಮಿಕ್ಸ್ ಮಾಡಿ ಕುಡಿಯಿರಿ. ಈ ರೀತಿ ಮಾಡುವುದರಿಂದ ಪಿತ್ತ ಶಮನವಾಗುತ್ತದೆ. ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸುವ ಮೊದಲು ವೈದ್ಯರನ್ನು ಸಂಪರ್ಕಿಸಿ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ದಂಡಪಾಣಿಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ತಾರಕಂ ನಿರವಧೇರ್ಭವಾಂಬುಧೇರ್ದಂಡಪಾಣಿಮನಿಶಂ ವಿಭಾವಯೇ ಚೇಲಧೂತ ಶಿಶುಪಾಸರೇಶ್ವರಂ ದಂಡಪಾಣಿಮನಿಶಂ ವಿಭಾವಯೇ. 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 तारकं निरवधेर्भवाम्बुधेर्दण्डपाणिमनिशं विभावये चेलधूतशिशुपासरेश्वरं दण्डपाणिमनिशं विभावये। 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 तारकं निरवधेर्भवाम्बुधेर्दण्डपाणिमनिशं विभावये। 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 चेलधूतशिशुपासरेश्वरं दण्डपाणिमनिशं विभावये। तारकं निरवदेर्भवाम्बुदेर्दण्डपाणिमनिशं विभावये। चेलधूतशिशुपासरेश्वरं दण्डपाणिमनिशं विभावये। तारकं निरवदेर्भवाम्बुदेर्दण्डपाणिमनिशं विभावये। चेलधूतशिशुपासरेश्वरं दण्डपाणिमनिशं विभावये। तारकं निरवदेर्भवाम्बुदेर्दण्डपाणिमनिशं विभावये। चेलधूतशिशुपासरेश्वरं दण्डपाणिमनिशं विभावये।